नमः श्रीयतिराजाय विवेकानन्दसूरये सच्चित्सुखस्वरूपाय स्वामिने तापहारिणे स्वामिने तापहारिणे। श्री गुरुभ्यो नमः। हरिः ओम। यथाग्नेर्दाहिका शक्ति रामकृष्णे स्थिता हि या सर्वविद्यास्वरूपान्तां शारदां प्रणमाम्यहम्। ओम नमो भगवते रामकृष्णाय। स्वागतं सर्वेषाम् अत्र अद्वैत सिद्धि विषयके अभ्यास सत्रे रामकृष्ण मिशन विवेकानंद शैक्षणिक शोध संस्थाने संस्कृत दर्शन विभागेन आयोज्यमानः अयम् अध्ययन यज्ञः भगवतः श्री रामकृष्ण परमहंस देवस्य जगज्जनन्याः श्री शारदा देव्याः युगाचार्यस्य श्रीमद्विवेकानंद स्वामिनः च दिव्य लीला क्षेत्रस्य बेलुड मठस्य परम पवित्र प्रदेशे प्रतिष्ठापितम् इदं शोध संस्थानं मानित विश्वविद्यालयः डीम्ड यूनिवर्सिटी इत्येतद्रूपेण विद्याम् उपसेवते। पंचोत्तर-द्विसहस्रतमे संवत्सरे संस्थापिते अस्मिन् मानित विश्वविद्यालये सप्तोत्तर-द्विसहस्रतमे वर्षे संस्कृत विभागः आविरभूत्। तीर्थदर्शिनां श्रीमद्विवेकानंद स्वामी चरणानां पुण्य नामधेयं शिरसा वहन् अयं विश्वविद्यालयः पावनं ब्रह्मयज्ञम् अनवरतं निर्वर्तयति। भगवतः श्री रामकृष्ण परमहंस देवस्य कृपया सुधियां सन्यासिनाम् आशीर्भिश्च संस्कृत विभागोऽयम् उत्तरोत्तर प्रावीण्य प्राप्ति साधन भूतेषु प्रकल्पेषु सदा उद्यमशीलः। शिष्टाः शिक्षकाः छात्राः च स्वाध्याय प्रवचनाभ्यां न प्रमदितव्यम् इत्येतद् विभागीय ध्येय वाक्यम् अनुसन्दधानाः सर्वदा अध्ययने अध्यापने शोध कार्येषु च निमग्नाः। नित्यकर्मभूत पठन पाठनादिना सह विभागेऽस्मिन् विचारगोष्ठ्यः शास्त्रार्थ व्याख्यानमालाः अभ्याससत्राणि च यथा समयम् आयोज्यन्ते। सम्प्रति विद्युदन्तर्जाल माध्यमेन ऑनलाइन आयोज्यमाना श्रवण मननानुकूला अंताराष्ट्रीया अभ्यास सत्रमाला शास्त्रार्थ श्रवणावसरम् उपकल्पयन्ती विदुषां व्युत्पित्सूनां च चेतांसि सुखयति। अयमत्र षष्ठः प्रकल्पः। प्रथमे पर्याये अर्थसंग्रह ग्रन्थम् अधीत्य द्वितीये व्याकरण शतकोटिं निरूप्य तृतीये सांख्यकारिकाः समधिगम्य
चतुर्थे क्रियास्वरूपं पाणिनीयतन्त्रे अवधार्य पंचमे धात्वर्थं वैयाकरणभूषणसारे पर्यवलोक्य संप्राप्तं षष्ठं पर्यायम् आगताः वयम्। अत्र श्रीमन्मधुसूदन सरस्वती स्वामिभिः विरचितम् अद्वैतसिद्धिग्रन्थम् अध्येष्यामहे। अद्य जुलै मासस्य 5 दिनाङ्काद् आरभ्य ऑगस्ट मासस्य 13 दिनाङ्कं यावत् रविवासरान् विहाय इदम् अभ्याससत्रं वर्कशॉप प्रचलिष्यति। शास्त्राध्ययनरूपः अयं यज्ञः पवित्र वेद मंत्र पाठेन उपक्रम्स्यते। कृष्णयजुर्वेदीयं तैत्तिरीयारण्यकगतं मेधासूक्तं पठिष्यन्ति रामकृष्ण मिशन विवेकानंद शैक्षणिक शोध संस्थानस्य संस्कृत दर्शन विभागस्य विद्यार्थिनः। श्री गुरुभ्यो नमः। हरि ओम। सहनावतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ओम शांति शांति शांतिः। ओम भद्रं कर्णेभिः शृणुयाम देवाः भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैः सुष्ठुवागुंसस्तनूभिः व्यशेम देवहितं यदायुः। स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु। ओम शांति शांति शांतिः। ओम यश्छन्दसा वृषभो विश्वरूपः छन्दोऽभ्योऽध्यमृतात् सम्बभूव समेन्द्रो मेघया शृणोतु। अमृतस्य देवधारणो भूयासं शरीरं मे विचर्षणं जिह्वा मे मधुमत्तमा। कर्णाभ्यां भूरिविश्रुवं ब्रह्मणः कोशोऽसि मेघया पिहितः श्रुतं मे गोपाय। ओम शांति शांति शांतिः। ओम मेधा देवी जुषमाणा नमागात् विश्वाचे भद्रा सुमनस्यमाना त्वया जुष्टानुदमाना दुरुक्तान् बृहद्वदेम विदथे सुवीराः। त्वया दुष्टऋषिर्भवति देवि त्वया ब्रह्मा गतश्रीरुतत्वया। त्वया दुष्टश्चित्रं विन्दते वसुसानो दुषस्वद्रविणो न मेधे। मेधां म इन्द्रो ददातु मेधां देवी सरस्वती। मेधां मे अश्विना बुभावा दत्तां पुष्करस्रजा। अप्सरासु चया मेधा गन्धर्वेषु चयन्मनः। दैवी मेधा सरस्वती सामां मेधा सुरभिर्जुषता स्वाहा। मेधा सुरभिर्विश्वरूपा हिरण्यवर्णा जगति जगम्या। ऊर्जस्वती वयसा
विद्वमाना सामाः मेधा सुप्रतीका दुषन्ताम् ॐ शान्ति शान्ति शान्तिः। कृष्ण यजुर्वेदीयं मेधा सूक्तं सस्वरं पठित्वा वैदिकं मंगलाचरणं कृतवद्भ्यः प्रियेभ्यः विभागीयेभ्यः छात्रेभ्यः धन्यवादाः। अद्वैत सिद्धि विषयकम् अभ्यास सत्रं भविता। अद्वैत वेदांतेषु प्रतिपादितानां तत्त्वानां खण्डयितुम् इच्छवः केचन शतदूषणी इत्यादि ग्रन्थान् विलिखितवन्तः। वादग्रन्थ परंपरा इयम् बहु कालात् प्रवर्तते। केचन मण्डयन्ति, तस्य खण्डनम् अन्यैः विद्वद्भिः क्रियते, तस्य पुनश्च समाधानं, तत्र पुनः खण्डनम् इत्येवं गच्छति। ये एवम् अद्वैत वेदांत तत्त्वानि खण्डयितुं यत्नं कृतवन्तः, तैः उत्थापिताः ये प्रश्नाः, तेषां समाधान रूपेण मधुसूदन सरस्वती स्वामिभिः अयं ग्रन्थः विलिखितः। एतेषां बहवः कृतयः विद्यन्ते। शास्त्रविद्यायाः मधुसूदन सरस्वत्यां पारमेव न आसीत्। विद्यायाः इयत्ता एव नासीदिति शृणुमः। मधुसूदन सरस्वत्याः पारं वेत्ति सरस्वती, पारं वेत्ति सरस्वत्याः मधुसूदन सरस्वती इति एवं शंसन्ति विद्वांसः। अद्वैत साम्राज्य पथिकैरुपास्याः वयम् इति स्वयं ते स्वामिनः उक्तवन्तः। तथापि अन्ते श्रीकृष्ण भक्त्या आवृत मनसः अभूवन्। हठेन केनापि वयं शठेन दासीकृता गोपवधू विटेन इति एवं श्रूयते तेषां वचनम्। अतः वेदान्तः भक्तिः इति द्वयमपि तेषु सम्मिलितं सत् ज्ञानपरिपाकं ग्रन्थरूपेण प्रावाहयत्। अतः एभिः विरचितः अयं ग्रन्थः शास्त्रार्थम् अधिगन्तुम् इच्छुभिः अवश्यम् अध्येयः। केचन एवमपि अभिप्रयन्ति, आदौ एव अद्वैत सिद्धि ग्रन्थे मिथ्यात्वलक्षणं व्याख्यातं प्रतिपादितं। पंच मिथ्यात्वलक्षणानि तत्र श्रुति प्रमाण सहितम् उक्तानि, किन्तु एतत् प्रतिपादनं तु प्रारंभे केवलं, ततः परम् अद्वैत सिद्धान्ताः अनेके प्रतिष्ठापिताः। इदमेव स्वीकृत्य अत्र अन्यत् किमपि नास्ति इति न मन्तव्यम्। यतः कस्यचन रोगस्य उपशमः तदा एव शक्यः यदा रोगनिदानं भवेत्, रोगस्य कारणं किम् इति सम्यक् अन्विष्यते, तदा एव तस्य परिहारः उपशमः सम्यक् भवेत्। अतः आदौ ब्रह्मज्ञाने यद् विघ्नायते अज्ञानम् अविद्या तत् आदौ परिहर्तव्या इति धिया तैः एवं क्रमेण उपक्रमः कृतः। अस्मिन् अध्ययन रूपे सत्रे उपसप्ततिः भागग्राहिणः
पञ्जीकरणं कृतवन्तः। तेषु सन्ति 23 विद्यार्थिनः, 11 शोधच्छात्राः, 15 अध्यापकाः, 8 सन्यासिनः, 9 अन्ये शास्त्रार्थं शुश्रूषवश्च। अस्मिन् अभ्याससत्रे अन्तर्जालद्वारा समागतानां सर्वेषां भवतां रामकृष्ण मिशन् विवेकानंद शैक्षणिक शोध संस्थाने संस्कृत दर्शन विभागे प्रीतिपूर्वकं स्वागतं व्याहरामः। अस्मन् मध्ये समुपस्थिताः सन्ति अस्य मानित विश्वविद्यालयस्य प्रतिकुलाधिपतयः, प्रो चान्सलर पूजनीयाः श्रीमदात्मप्रियानंद स्वामी चरणाः। अस्य मानित विश्वविद्यालयस्य जनिम् आरभ्य 15 वर्षाणि पूज्याः कुलपतिपदम् अभूषयन् सम्प्रति प्रतिकुलाधिपतिपदं प्रो चान्सलर इति पदम् अधिरूढाः भारतीय ज्ञान परंपरायां बद्धादराः, संस्कृत भाषायाः शास्त्राणां च संरक्षणे संवर्धने सर्वान् प्रोत्साहयन्ति। श्रीचरणाः स्वयं वेदान्तस्य अध्यापने मनने निदिध्यासने निरताः। आश्रमवासिनः ब्रह्मचारिणः सन्यासिनः च अनुदिनं गीतोपनिषदः सशांकर भाष्याः पाठयन्ति। तेषां व्याख्यानेषु वेदान्तः, विज्ञानं, जीवनानुभवः सर्वं समुल्लसति। अतः जिज्ञासुषु विस्पष्टं बोधं जनयति। प्रणतिपुरस्सरं स्वामिनां स्वागतं व्याहरामः। संस्कृत विभागोऽयं स्वामिपादानां शुभाशीर्भिः वरीवृध्यते। आशीर्भिः अस्मान् अनुगृह्य शास्त्र व्याख्यान रूपं यज्ञम् इमं स्ववचोभिः प्रवर्तयन्तु इति श्रीचरणेषु सश्रद्धं निवेदयामः। ओम यो ब्रह्माणं विदधाति पूर्वं यो वै वेदांश्च प्रहिणोति तस्मै तंहदेवम् आत्मबुद्धिप्रकाशं मुमुक्षुर्वै शरणमहं प्रपद्ये। निष्कलं निष्क्रियं शान्तं निरवध्यं निरञ्जनम् अमृतस्य परं सेतुं जगथेन्द्रमिवानलम्। यदा चर्मवदाकाशं वेष्टयिष्यन्ति मानवाः तदा देवमवज्ञाय दुःखस्यान्तं भविष्यति। These are 3 mantras at the very end of the Shvetashvatara Upanishad. And the mantra beginning with Yo Brahmanam Vidadati Purvam is the one which is used by brahmacharyans at the time of receiving the sannyasa diksha from the Guru. This is used to the pranama mantra of the Guru at the sannyasa ceremony. And the mantra beginning with Yada Charmavada Akasham emphasizes the most important truths underlying the entire structure of the Bharatiya Jnana Sampradaya Parampara, which is without realizing the Supreme Self, the Atman within, as identical with the Brahman, Atma Brahma Aikya Jnana, sorrow cannot end. This has been repeatedly emphasized by the Upanishads and elaborately discussed by Bhagavan Bhashyakara Shankaracharya. And
all the acharyas of all the traditions of Vedanta. Now, humankind is in terrible distress and crisis. People are crying. In the past couple of years, the corona pandemic, COVID-19, has devastated the whole globe. People don't have peace. They can't mix with people. They can't socialize. They're crying because they did not convert this great challenge as an opportunity to go within. Prajahati yada kaman sarvan artha manogatan atmanyev atmanatushta stitapragyastudachyate. This is the statement of Bhagavan Sri Krishna in the Bhagavad Gita defining the Stitapragya. And Shankara Bhagavad Pada, commenting on this verse, raises a very interesting question. Manogatan sarvan kaman prajahati, gives up all the desires of the mind, then he'll become mad. Tushti, satisfaction, fulfillment comes to a person only by satisfying some desire or the other. It may be a lower desire, even a higher desire. Study of Shastras is a higher desire. Meditating is a higher desire. Some kind of desire you must possess to be able to be sane. Unmatta pramatyasya, that is a statement he makes. If all desires are given up, he will become mad. Where is the cause of pushti, fulfillment? Then he says, look at the second line, Atmanyev Atmana Tushta. This is a great concept in the Vedantic tradition on which the entire edifice of the spiritual heritage of India rests. Go within. Kaschadhira pratyagatmanamekshad avrita chakshara amrtattvamichan. Amritasya setu, the statement which was made in the Shvetashvara Upanishad, the bridge to immortality. Ramachandra, Bhagavan, he constructed the bridge to go to Sri Lanka. Allegorically, if you can think of it, Sita Devi may be compared to the Jivatma, which has been hijacked by Dashanana, the 10 Indriyas, and the Bhagavan, the Paramatman, rescued the Jiva by building a setu, because he is Amritasya setu. He is a setu to attain immortality. And that Bhagavan, Advaita Vedanta says, is not outside you. It is your own higher self. Shankaracharya, the great Bhashyakara, the Bhagavan Sarvajna, repeatedly emphasized the Atma Brahma Aikya Jnana is the import and the purport of all the Upanishads and all the Shastras. You are not this little self of the organic dimension encased in a body with a little mind. You are that infinite self. This is the purport of what is known as the Mahavakyas, the identity statements. And to explain these identity statements, so many scriptures have been written. But the most vital part of the Indian spiritual heritage and tradition is none of these scriptures is mere polemical or intellectual. This is one fundamental difference between the Indian Bharatiya approach and the Western approach, where even religion and philosophy can be studied academically. A philosopher in the West, like Bertrand Russell, for example, he may be an extraordinary philosopher, but he may not believe in what he is teaching, he may not practice it. But in India, no. If you have to be a person who teaches darshana, which is the name for philosophy, seeing darshana, pratyaksha, which is not through the senses, is sakshad, aparokshad brahma. Not through the senses, but yogaja pratyaksha, through a higher pratyaksha, arising of the divine yoga.
Atindriya, beyond the senses, you actually see, intuit. So Darshana, Shastra, is meant for realization of the supreme truth and not for academic exercise. All these polemical texts which came later on are also leading only to that, to convince you about the truth of Advaita. All the acharyas of all the schools of Vedanta agree that within this little body and mind of an individual being, there is the glorious inner self. Whether this individual inner glorious self is one with the Paramatman or part of the Paramatman or different from eternally dependent, these are all debates which can go on endlessly. We should never get lost in these debates. The last word in Vedanta, as far as I have understood, was spoken by Bhagavan Sri Krishna in the Bhagavad Gita, because he gave the essence of the Upanishads. Sarvo Upanishado Gavo Dogdha Gopalanandana Artho Vatsas Sudhir Bhokta Duktham Gitamritam Mahat. This great Gitamrita, the nectar of the Gita, what is the last realization that a person gets? We have heard it repeatedly from late, most revered Swami Tapasyananda Ji, who was my mentor for several decades, teaching me the truths of spirituality and Vedanta. He said, look at what Sri Krishna says. Ahankaram balam darpam kamam krodham parikram vimuccha nirmama shanto brahma bhuyaya kalpate. He becomes Brahma Bhuya, Brahma Bhuta, and what happens to him? Brahma Bhuta prasannatmana shochati nakangshati samasarveshu bhuteshu vad bhaktim labhate param. Extraordinary teaching, he gets parabhakti after becoming Brahma Bhuta. Then what happens to him? Bhaktya mam abhijanati avan yaschaspi tattvataha tato mam tattvato jnatva vishate tadanantaram. The phrase tattvata occurs in the Gita several times, but this is the only verse in which tattvata occurs in the first line and the second line. Tattvata as it is. What is the final realization? Vishate tadanantaram. Anantaram, thereafter, tat, that Vishate enters. He enters into the divine life. He does not go into the polemical discussion whether he becomes one with it or remains separate or becomes part of it. You become divine. And what is the consequence of becoming divine? Sarva bhuta hiterataha. Vasantaval lokahitam charanta, Shankara would put it. You see yourself and everywhere, all beings in your own self, and become intensely compassionate, and you serve everybody, keeping Advaita intact. Sarva bhuta sthitam yomam bhajat ekatvamasthita sarvatha vartamanopi sayogi maivartate. Ekatvamasthita, very interesting verse in the Bhagavad Gita. He keeps ekatva. He keeps the oneness of the divine intact and worships the Lord where? In all the beings. This is the acme of Advaita, and therefore these workshops which we are conducting should not be taken as a study of polemical texts for intellectual understanding and feeling great delight in Shastrananda. Beyond that is the Bhajanananda and Brahmananda. They should lead us inward based upon the conviction which we receive from these great acharyas in the Advaita Vedanta. As Shankara so tellingly, poignantly, and prayerfully tells us,
Nahi upekshatavyam iti shruta anukampaya matrivat. With the touching remark in the Kathoparishad Bhashya, Bhagavan Shankara says, this should not be neglected, this great Shastra, which talks about Atma Brahma Aikya Jnana, which alone can end misery. Tam Atmastam yenu vashanti dhiraha tesham shanti shashvati netaresham. Tam Atmastam yenu vashanti dhiraha tesham sukham shashvatam netaresham. None else will get true happiness or true peace except one who has realized the Atma within as identical with the Supreme Self, Atma Brahma Aikya Jnana. This knowledge, which has been imparted to us through the great scriptures, the Shruti, the Upanishads, should not be neglected. Please don't neglect this. Attend to this. Shrodabhyo mantavyo rididchasitabhya, Yajnavalkya pleads to us. Nahi upekshatavyam iti shrutir anukampaya. With great compassion, the Shruti is telling us, like a kind mother. Look at the statement of the great Bhashyakara, such a great Jnani. So touchingly he says, like a mother, Janani, how compassionately she will tell the child, oh my child, don't neglect this. Iti shrutir anukampaya matruvat. In another place he says, Matrapatra sahasrebhyo paramahitaishana vedena upadishtam shantadarpaihi adaraniyam mitarthaha. Kathoparishad. Thousands of parents, mothers and fathers, all put together the kind of compassion which they will have for the children. Even more than that, the Shruti, the Vedas, the Upanishads, Shastras, the Rishis, all of them are speaking to us, talking to us, telling us repeatedly. This has to be carefully cultivated. Adaraniyam means carefully cultivated. Because with so much compassion, the Shruti is telling us. In the modern times, Swami Vivekananda, following Sri Ramakrishna Paramahamsa, made Vedanta accessible and simple. Exactly like Shankara did when he did the Shankara's Bhashyas. Even a school boy with a little understanding of grammar will be able to easily read and understand. Shankara was such a great scholar, but he chose to write in the simplest of language great, profound truths. That is the genius of this great Acharya. As the case of Sri Ramakrishna Paramahamsa, Swami Vivekananda. The greatest truths are the simplest. Swami Vivekananda therefore once said, Advaita is the simplest. I can teach Advaita to even a child because that's your own self. Bhagavan Ramana Maharshi of the southern part of India in the modern times, he said, somebody came and asked him, am I an adhikari for the study of Vedanta? Then he said, repeat the sentence. Did you say I? Yes, you are an adhikari. Anybody who feels and says I is an adhikari because the whole of Advaita Vedanta is inquiry into the nature of your own self. In a place in the Brahma Sutra Bhashya, Shankara says, in a sense, everybody is an Atmagyan. Everybody knows himself, but we do not know exactly the nature of ourselves, and therefore Brahma Jigyasa, Atma Jigyasa, inquiry is necessary. Swami Vivekananda put the whole thing in 4 simple sentences, which Swami Tapasyan used to call the new Brahma Sutras. Vedanta Sutras, each soul is potentially divine. The goal is to manifest this divinity within by controlling nature, external and internal. Do this either by work, worship, psychic control, or philosophy. By one or more or all of these, and be free. This is the whole of religion. Doctrines or dogmas or rituals or books or forms are but
secondary details. Exactly, Bhagavan Shankara said, don't have over much interest in anything except the self or the Atma. In one place, the Aitriya Bhashya, he raises a question. Why is that the Shruti talks about the Srishti and the creation, etc., which don't appear to be quite congruent? He says the Shruti is just not interested in discussing these things. The Shruti wants to awaken your higher consciousness and make you realize the self. Since you constantly keep asking about creation, etc., some kind of a tentative answer it gives. So this is the fundamental truth about the whole thing. The series of workshops with the Department of Sanskrit and Philosophy and the very dynamic leadership of Swami Japasiddhananda ji, who has constant passion for propagation of the Shastras fully in Sanskrit for the benefit of particularly the teachers and students of philosophy and Sanskrit all over India and abroad through this online virtual mode technology. The whole purpose is to give a taste of how much energy and time these great acharyas have spent only to awaken our higher consciousness. So their efforts should not go a waste, and they are constantly blessing us because holy thoughts don't disappear. Swami Vivekananda famously said, if a holy man sits in a cave and thinks half a dozen holy thoughts, though and dies there, these thoughts will penetrate the walls of the cave, will travel all over the world and fasten on to some heart somewhere and work out there. So we are all the children of the great rishis, Amritasya Putraha. We are so blessed that we are born in this holy land of Bharatavarsha, and we are the children of the rishis who have given us the divine wisdom, the Brahma Jnana, Atma Brahma Aikya Jnana, through the Upanishads and the Shruti. The commentary has been given on these various texts by the various acharyas, be it Shankara, Ramanuja, Mathva, Vallabha, Nimbarka, Achanda Bhedabhada school, whatever be the school of Vedanta. The fundamental thing is you are divine, a divine spark is there within you, and you are that infinite self. You are not a narrow, little, organic being encased in a body-mind. Awaken that higher consciousness within. Swami Vivekananda once said, I have taught nothing except awake, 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 awake. He's very fond of repeating that famous statement of the Kathopanishad, Uttishtata Jagrata Prapya Varan Nibodhata. Prapya Varan, the great saints and sages and the rishis, we are now approaching, sitting at the feet of these rishis, Pranipatena Pariprashnena Sevaya, the seva which we can do to the rishis is to respectfully, with great faith, with Shraddha, study these scriptures and awaken the higher consciousness within by their grace. Shraddhasva, Tata Shraddhasva. This is a statement in the Ashtavakra Samhita, or the highest of the Advaitic texts. It says first believe, believe. So we, with great Shraddha, will embark upon the study of the Advaita Siddhi by Madhusudana Saraswati, and we are extremely fortunate that we have been able to get an excellent Acharya to expound this text. For 40 days is not a small task. He has kindly accepted, and we are also doubly fortunate to have Acharya Madhusudana Manindra Shastri is a well-known scholar. I will not call him a scholar, he is a practitioner.
He lives Vedanta and therefore he teaches it because that is his passion from within. He teaches, and he will now give us the introductory. So all of you, please attend without missing a single class, and we are recording the whole thing, and ultimately these resources will be available for everybody in the e-resource of the Ramakrishna Mission Vivekananda University. We welcome all of you to listen carefully, Shravana, then meditate upon them, Manana, and dive deep and get absorbed in these teachings within Dhyasana, so that Atmavare Prashtavya, that is the purpose. May we all be blessed with Atma Jnana, Atma Brahma Aikya Jnana in this very life. This blessed human life has been given to us by God. So let us utilize this. Asupte amrite kalam nayat Vedanta chintaya. Till you get asleep, fall asleep, till you die, fill yourself with Vedanta thoughts. Now let us embark on this journey. The first, the preliminary remarks, keynote address will now be delivered by Acharya Vanidrev Shastri. सादरं कार्तज्ञं वहामः स्वामी चरणेषु स्वामिनः समयं प्रकल्प्य अत्रोपस्थाय उद्घाटन भाषणेन सत्रमिदं अनुगृहीतवन्तः श्रीमद् आत्मप्रियानंद स्वामी पादेभ्यः मुहुर्धन्यवादाः प्रणामाश्च। अभ्यास सत्रस्य अस्य आद्ये सत्रे अस्माकं मध्ये उपस्थिताः सन्ति महामहोपाध्यायाः डॉक्टर मणिद्रविड महोदयाः। प्रारंभ सत्रे तैः तात्विकं भाषणं कीनोट एड्रेस विधीयते। सर्वेषां सुपरिचिताः इमे वरीयांसः विद्वांसः। सम्प्रति तमिळुनाडु राज्ये चेन्नई नगरे मद्रपुरी संस्कृत महाविद्यालये मद्रास संस्कृत कॉलेज इत्यत्र मीमांसाध्यापकत्वेन शास्त्रं सेवमानाः द्रविड महाभागाः शास्त्रम् अधिजिगांसूनां बाढं परिचिताः। तेषां नूतनतया परिचयः कारणीयः नास्ति, तथापि द्वित्रवचनैः किञ्चिदुच्यते। बहुभ्यः ज्येष्ठेभ्यः विद्वद्भ्यः तैः शास्त्राणि अधीतानि। व्याकरणे शिरोमणिः, मीमांसायां शिरोमणिः, वेदान्ते मीमांसायां च आचार्याः इमे। वेदान्तेषु तैः शोधकार्यम् अपि कृतम्। इदं सर्वम् अधुनातनकाले यद्वयं विद्याभ्यासः इति यं वदामः तद्दृष्ट्या उच्यते। वस्तुतः एतेषां तु शास्त्र व्युत्पत्तेः सीमा एव नास्ति। अतः एव द्विवारं महामहोपाध्यायोपाधिना इमे सभाजिताः। सम्प्रति बहुषु संस्थासु इमे सेवारताः सन्ति। यथा चेन्नई विश्वविद्यालये अध्ययन परिषदः सदस्याः बोर्ड ऑफ स्टडीज मेंबर इति रूपेण सेवमानाः। तिरुपतौ श्री वेंकटेश्वर वेद विश्वविद्यालये एकेडमिक काउंसिल इत्यत्र सदस्याः। एवं अन्यत्रापि बहुषु संस्थासु एतेषां
मार्गदर्शनं प्रेरणा च विद्यते। षड्विंशत्यधिक प्रशस्तिभिः इमे भूषिताः, यथा महर्षि बादरायण व्यास सम्माननम्, अद्वैतवाद दिग्गज इति भाण्डरिकरे मठ इत्यस्मात्, शास्त्र निधिः इति अवधूत दत्त पीठात्, एवं अनेकेषां सम्मानानां भाजनम् इमे विद्वांसः। एवं भूताः अस्य अभ्याससत्रस्य उद्घाटन वेलायां समुपस्थिताः इति वयं मोदामहे। अस्य विद्यासत्रस्य यः मुख्यः व्याख्याता डॉक्टर महेश्वरन् महोदयः, तस्य इमे गुरवः। महेश्वरन् सदृशाः बहवः विद्वांसः द्रविड महाभागैः व्युत्पादिताः शास्त्रेषु समग्रे देशे तत्र तत्र स्थिताः ते विद्वांसः यां सेवां निर्वर्तयन्ति, तत्र पृष्ठतः आधारशिलारूपेण शास्त्रार्थः पाठितः, शास्त्रेषु व्युत्पादिताः इमे विद्वांसः द्रविड महाभागैः एव। एवं भूताः अत्र समुपस्थिताः इति सन्तोषं वहामः। महोदयस्य हार्दिकं स्वागतं व्याहृत्य उद्घाटनसत्रे प्रधानं भाषणं विधीयताम् इति निवेदयामः। महोदय। श्री गुरुभ्यो नमः। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरु साक्षात् परं ब्रह्म तस्मै श्री गुरवे नमः। सदाशिव समारंभां शंकराचार्य मध्यमाम् अस्मदाचार्य पर्यन्तां वन्दे गुरु परंपरा। परम सम्मान्यानां प्रतिकुलाधिपतीनां स्वामी श्री आत्मप्रियानंद जी महाराजानां चरणनलिनयोः प्रथमतः मदीयान् प्रणामान् निवेदयामि। ततः परम् अत्र उपस्थिताः ये सन्यासिनः जपसिद्धानंद प्रभृतयः सन्यासिनश्च विद्वांसश्च तेषाम् अपि चरणारविन्देषु मदीयान् प्रणामान् निवेद्य उपस्थितान् विदुषः छात्रान् एवं ये श्रोतारः सन्ति तांश्च यथा योग्यं सम्मान्य प्रकृत विषये मदीयां वाचं यथामति व्यापारयामि। अद्वैत सिद्धि ग्रंथस्य अभ्यास सत्रं प्रारभ्यते इति एषः विषयः अस्माकम् अतीव प्रमोदास्पदम्। अद्वैत सिद्धि ग्रंथस्य अध्यापनम् अध्ययनम् इदं द्वयमपि सर्वेभ्यः रोचते इति अस्माभिः न चिन्तनीयम्। किमर्थम् अहम् एवं वदामि इत्युक्ते बहवः एतस्य ग्रन्थस्य जटिल परिष्कारेण विमूढाः सन्तः अयं ग्रन्थः प्रायः मुमुक्षूणाम् उपयुक्तः न भवेत् इत्यपि चिन्तयन्ति। अस्तु, अस्य ग्रन्थस्य का उपयोगिता अस्ति इति इमं विषयम् अधिकृत्य मया किञ्चित् उपन्यस्यते। पश्यन्तु, अहम् एकं
विषयं स्मारयितुमिच्छामि। ब्रह्मसूत्र भाष्ये द्वितीयाध्यायस्य द्वितीयपादारम्भे भाष्यकारः एकां शङ्कां प्रदर्श्य तदुपरि समाधानं दत्तवन्तः। का तत्र शङ्का वर्तते? ब्रह्मसूत्रेषु द्वितीयाध्यायस्य द्वितीयपादः परमतनिराकरणपरः। भाष्यकारास्तत्र शङ्काम् उत्थापयन्ति। अस्माकम् इदं वेदान्तमीमांसाशास्त्रं मुमुक्षूणां कृते एव प्रणीतं वर्तते। कस्यचित् सिद्धान्तस्य युक्तिभिः साधनं, कस्यचित् सिद्धान्तस्य युक्तिभिर्दूषणम् इत्येतत् अस्माकं कार्यं नास्ति। मुमुक्षुभिः यत् प्रार्थितम् आत्मनस्तत्त्वज्ञानं तदेव अत्र निरूपणीयं, तद् अनुकूलं यदस्ति तत् सर्वं निरूपणीयम्। तर्हि वेदान्तानां तात्पर्यनिरूपणं समीचीनम्। वेदान्तार्थस्य अन्यथा नयनं क्वचित् मतान्तरीयैः दार्शनिकैः क्रियते चेत् तस्य खण्डनं कृत्वा अयमेव वेदान्तार्थः इति प्रतिष्ठापनम् इदं न्याय्यम्। किन्तु परमतं प्रविश्य तत्रत्य दूषणोद्घाटनं कियत् समञ्जसं भवति मुमुक्षुवधिकारिके वेदान्तमीमांसाशास्त्रे इति शङ्काम् उद्घाटितवन्तः आचार्याः भाष्यकाराः। अनन्तरम् एवं समाहितवन्तः, यद्यपि अस्माकं परदोषप्रकटने नास्ति प्रवृत्तिः, तदस्माकं कार्यमपि न, किन्तु अस्य काचन उपयोगिता एवं जायते यत् यदि वयं दर्शनान्तरसिद्धान्तस्य निराकरणं मुमुक्षून् प्रति न निवेदयामः, केवलं स्वसिद्धान्तमेव प्रदर्शयामः, तदा केषाञ्चित् मुमुक्षूणाम् एवमपि मतिः सम्भाव्यते यत् अयमेकः मोक्षार्थं मार्गः अस्ति, सोऽप्यपरः मार्गः अदूषितत्वात् अदुष्टः भवति सोऽपि मार्गः, अयमेकः पन्थाः सोऽपि एकः पन्थाः, प्राप्तव्यं लक्ष्यं तु एकमस्ति इति केषाञ्चित् मुमुक्षूणां प्रतिभायात्। एवं प्रतिभानेनापि अस्माकं का हानिः? अस्माकं हानिर्नास्ति। आचार्याणाम् उपरि विश्वासेन ये समागताः मुमुक्षवः शिष्याः तेषां भवति हानिः। यत्ते कदाचित् स्वेच्छया दर्शनान्तरमपि आलम्ब्य मोक्षं प्राप्तुं प्रयतेरन्, परन्तु न स्वलक्ष्यं लभेरन्। आचार्येण तु इदं कर्तव्यमस्ति यत् स्वशिष्याणाम् अज्ञाननिवारणम्। एवञ्च यथा मुमुक्षूणां हितं भवति तद् वक्तव्यम् आचार्येण, तदर्थं परमतनिराकरणमपि अत्र उपयुज्यते इति भाष्यकाराः निरूपयन्ति। अस्तु, मया तु एकं सोपानम् अग्रे गत्वा इदमुक्तं परमतनिराकरणमपि कथञ्चित् उपयुज्यते इति, परन्तु अद्वैतसिद्धिकाराः अस्मिन् विषये स्वकीय सीमाम् अनुल्लङ्घ्यैव प्रवृत्ताः इति अहं चिन्तयामि। अद्वैतसिद्धिकाराः श्रीमन्तः मधुसूदन सरस्वती स्वामी पादाः वेत्ति पारं सरस्वत्याः
मधुसूदन सरस्वती मधुसूदन सरस्वत्याः पारं वेत्ति सरस्वती इत्येवं गौड़ ब्रह्मानंद श्री चरणैः स्तुताः अस्मिन् ग्रन्थे नाम एतद् ग्रन्थस्य रचनायां कथं प्रवृत्ताः इति इमं विषयं त एव वदन्ति। ते वदन्ति बोधाय वादिविजयाय च सत्वराणाम् अद्वैत सिद्धिरियमस्तु मुदे बुधानाम्। प्रथमतः बोधाय, पश्चात् वादिविजयाय। ग्रन्थस्य अस्य निर्माणं केवलं परमत निराकरणार्थमेव न संजातम्। इदम् अस्माभिः अवश्यं ज्ञातव्यमस्ति। मुमुक्षूणां स्वकीय वेदांत प्रक्रियायाः अवबोधार्थमपि अयं ग्रन्थः विरचितः अस्ति। बोधाय वादिविजयाय च। वादिविजय रूपः यः अंशः सः इदानीं बहूनां दृष्टिपथे प्राधान्येन प्रकाशते इति अन्यत्, परन्तु बोधस्यापि अस्मिन् ग्रन्थे महान् अवसरः वर्तते इति अहम् एतेन वा द्वित्राभ्यां वा उदाहरणाभ्यां प्रदर्शयामि। एकम् अतीव प्रधानम् इदम् उदाहरणमस्ति यत् बोधस्य कृते कथम् उपयुज्यते अयं ग्रन्थः इति निरूपणे अस्माकम् अतीव महत्त्वपूर्णं स्थानं बिभर्ति। अस्माभिः इदं ज्ञायते उपक्रमोपसंहारौ अभ्यासः अपूर्वता फलम् अर्थवादोपपत्ति च लिंगं तात्पर्य निर्णये। कस्यचित् वाक्य समूहात्मकस्य प्रकरणस्य किं प्रधानतया अयं वाक्य समूहः रचितः अस्ति अथवा अस्य प्रकरणस्य प्रधान प्रतिपाद्यं किमस्ति एतन्निर्णयाय इमानि षड्विधानि तात्पर्यलिंगानि उपयुज्यन्ते। सामान्यतः वयं पश्यामः तर्हि उपक्रमः एवमस्ति, उपसंहारः अस्ति, उपक्रमोपसंहाराभ्याम् अयमेव विषयः तात्पर्यविषयः, एवम् अभ्यासः वर्तते। एतत् सर्वं तु अस्माभिर्दृश्यते पठ्यते अपि, किन्तु उपक्रमोपसंहारयोः एकरूपता वा पुनः पुनः एकस्यैव विषयस्य अभ्यस्यमानता वा एवमेव अन्यान्यपि तात्पर्यलिंगानि यानि सन्ति तानि लिंगानि कथं वेदस्य इदमेव तात्पर्यम् इति विषयम् अवबोधयितुं ज्ञापयितुं शक्नुवन्ति। तद्विषये लिंगं नाम ज्ञापकम्। एतानि षड्विध लिंगानि कथं लिंगानि भवितुमर्हन्ति तात्पर्यस्य वेद तात्पर्यस्य इति। अस्मिन् विषये यदि व्युत्पादनम् अपेक्ष्यते तर्हि समीचीनं व्युत्पादनम् अद्वैत सिद्धि ग्रन्थे एव अस्माभिर्दृश्यते, नान्यत्र तादृशं विवरणमस्ति। यदि तत्र अद्वैत सिद्धि ग्रन्थः आगमबाधोद्धार प्रकरणे अयं विषयः आगच्छति, अद्वैत सिद्धि ग्रन्थः तत्रत्यं लघुचन्द्रिका व्याख्यानं च यदि अस्माभिः परिशील्यते तदा एतेषां तात्पर्यलिंगानां कथं तात्पर्यनिर्णये समुपयोगः अस्माभिः कर्तव्यः इति विषयः मुमुक्षूणाम् अत्यन्तोपयुक्तः अत्र ज्ञातुं शक्यते। एकः अयं विषयः। इतोपि विस्तरं कर्तुं मम इदानीम् अवकाशः नास्ति, तथापि अहं संक्षेपेण अयम् एकः विषयः अस्ति इति बिन्दुमात्रं निक्षिप्य अस्माद् विषयाद् विरमामि, अन्यत्र गच्छामि। बोधस्य कृते इदमेकम् उदाहरणम्, इतोपि बहु वर्तते।
प्रतिकर्म व्यवस्था इति एकः विषयः अस्माकम् अस्ति। अस्माकम् इत्येव न सर्वेषाम् अपि दार्शनिकानां प्रमाणेन प्रमाता कञ्चित् विषयं यदा अवगच्छति तदा सा अवगम प्रक्रिया कीदृशी इति निरूपणीयं वर्तते। सर्वेपि निरूपयन्ति। आत्मा मनसा संयुज्यते, मनः इंद्रियेण, इंद्रियम् अर्थेन, तदनन्तरम् आत्मनि समवायसम्बन्धेन ज्ञानम् उत्पद्यते। एवं रीत्या प्रक्रियां निरूपयन्ति खलु तार्किकाः। तद्वत् अस्माकं व्यवस्था कीदृशी वर्तते इति सामान्यतः विवरणादौ किञ्चित् वयम् अवगन्तुं शक्नुमः। वेदान्तपरिभाषायामपि निरूपितमस्ति। परन्तु या प्रक्रिया विवरणाचार्यैः प्रदर्शिता तस्यां प्रक्रियायां यदि अन्तः प्रविश्य विचारं कुर्मः, संशोधनं कुर्मः, तर्हि परैः दार्शनिकैः उद्भाविताः ये दोषाः ते अस्मान् आकुलयन्ति। यावत्पर्यन्तम् अयम् आकुलीभावः न दूरीक्रियते तावत्पर्यन्तं कथम् अस्माकं प्रक्रिया अस्माकं हृदयङ्गमा भविष्यति। अतः अस्मदीय प्रक्रियायाः सम्यक् अवगमार्थमपि अद्वैतसिद्धिग्रन्थस्य अपेक्षा वर्तते। वादिविजयाय च इति द्वितीयः अंशः अस्ति। वादिविजयः कथम् अत्र प्राप्तः इत्युक्ते इतः प्रागपि वस्तुगत्या अद्वैतम् इति एकः सिद्धान्तः अस्ति चेत् स सिद्धान्तः प्रायेण सर्वैरपि इतरैर्दार्शनिकैः निराक्रियते एव। सर्वत्र शरीरे एकः आत्मा इति यत् आत्मैकत्व दर्शनमस्ति, अस्य दर्शनस्य विरोधिनः सर्वेपि दार्शनिकाः एकमेव इदम् अद्वैत दर्शनम् अद्वैतमेव वर्तते इति स्थितिः। एवं सति अन्ये ये दार्शनिकाः सन्ति, तत्र नैयायिकादयः बहवः सन्ति, परन्तु अस्माकम् अद्वैतसिद्धिग्रन्थस्य लक्ष्यभूताः भवन्ति द्वैतिनः इति इदानीं प्रचारपथे आगताः। वस्तुतः प्राक्तने काले सांख्याः, तार्किकाः सर्वेपि ये आत्मभेदवादिनः सर्वेपि द्वैतिनः एव। परन्तु इदानीं विशिष्य मध्वाचार्य प्रवर्तित संप्रदायानुसारिणः द्वैति पदवाच्या संवृत्ताः सन्ति। तत्रैव संकेतः वर्तते द्वैतिनः इति। तत्र व्यासराजतीर्थाः, व्यासतीर्थाः इत्यपि तेषां व्यवहारः अस्ति। तैः अद्वैत ग्रन्थानां प्रायः तेषां काले यावन्तः उपलब्धाः अस्माभिः अनुपलब्धाः अपि तावताम् उपलब्धानां ग्रन्थानाम् आलोडनं कृत्वा सम्यक् दर्शनं कृत्वा कुत्र कः दोषः वक्तुं शक्यते इति विचिन्त्य तत् दोषकथनार्थमेव एकः ग्रन्थः न्यायामृतम् इति नाम्ना प्रणीतः। एकः अंशः अस्माभिः स्मर्तव्यः अस्ति। तेषाम् अयं सिद्धान्तः वर्तते, मुमुक्षुभिः केवलं तत्त्वं भगवत्तत्त्वं ज्ञात्वा तद् उपासनमात्रं क्रियते चेत् तावता मोक्षः भवतीति न, तेन सहैव अन्यदपि तेषां कर्तव्यम् आपतति, यत् आत्मीकत्व दर्शनस्य खण्डनं, निराकरणम्, एवञ्च परमत निराकरणमपि कर्तव्यं, स्वमतस्य पोषणमपि कर्तव्यम् इति अंशद्वयं कर्तव्यम् इति तेषां सिद्धान्तः। तदनुसारेण तैः परिच्छेदचतुष्टययुक्तः न्यायामृत
नामकः कश्चित् ग्रन्थः विरचितः। यद्यपि अस्मिन् ग्रन्थे अद्वैतस्य उपरि यानि दूषणानि उद्भावितानि सन्ति, एतेषां दूषणानां प्रायः समाधानं तत्प्राग्वर्तिभिरेव बहुभिः आचार्यैः विषकलिततया तत्र तत्र निर्दिष्टमेव वर्तते। एवञ्च तदर्थम् अस्माभिः पृथक् ग्रन्थनिर्माणं कर्तव्यमिति कापि अपेक्षा नास्ति। ये प्राक्तनान् ग्रन्थान् सम्यक् आलोडयन्ति तेषां कृते न्यायामृतग्रन्थदर्शनवेलायाम् एव तस्य समाधानं स्फुरति। यतः एवं नास्ति अस्माकं सिद्धान्तः, कथम् आरोपः क्रियते इति ज्ञातुं प्रभवन्ति ते पण्डिताः। तथापि तत्समाधानानि न एकत्र सङ्कलितानि सन्ति, यतः प्राक्तनाः ग्रन्थकाराः केवलं परमत निराकरणार्थम् अथवा परकीय दूषणोद्धारणार्थमेव कञ्चित् ग्रन्थं न प्रणिन्युः। तेषां तु स्वमत स्थापने एव वादकथायाम् अतीव आदरः अस्ति, न जल्पकथायाम्। परन्तु मधुसूदन सरस्वती स्वामी पादैः तादृशम् एकं कार्यं कृतं यत् येन क्रमेण परिच्छेद चतुष्टयेन न्यायामृते दूषणानि कृतानि, तेनैव क्रमेण परिच्छेद चतुष्टयात्मके अद्वैत सिद्धि ग्रन्थे सर्वेषां दूषणानां पराकरणं निराकरणम् अत्र कृतमस्ति। मधुसूदन सरस्वती स्वामी पादैः स्वयमेव इदं निर्दिष्टमस्ति। स्थितानि ग्रन्थेषु प्रकटमुपदिष्टानि गुरुभिः गुणो वा दोषो वा न मम परवाक्यानि वदतः। तर्हि अस्मिन् ग्रन्थे तत्र तत्र स्थिताः एव युक्तयः मया सङ्गृहीताः, गुरुभिः उपदिष्टाः युक्तयः सङ्गृहीताः, मम किमपि नास्ति। तर्हि ग्रन्थकरणं किमर्थम् इत्युक्ते एकं फलं वर्तते। किं वर्तते? परन्त्वस्मिन् अस्ति श्रमफलमिदं यत् निज धिया मम बुद्धिम् उपयुज्य मया किञ्चित् कार्यं कृतमस्ति। किं कार्यं? श्रुतीनां युक्तीनाम् अकलि गुरुवाचाञ्च विषयः। श्रुतिः श्रवणं, गुरूपदेश आचार्योपदेश एव आचार्योपदेशाभ्यामेव श्रुत्यर्थः ग्राह्यः इति भगवत्पादाः अथकृत् वदन्ति। तर्हि गुरुवाचां श्रुतीनां युक्तीनाञ्च विषयः समानो विषयः। यथा समानो विषयः भवति सः मया अत्र अस्मिन् ग्रन्थे निर्धारितः अस्ति, सङ्कलितो वर्तते। भवद्भिर्ज्ञातुं शक्यते श्रवणं च विषयः अन्यः, परन्तु यदा मननं क्रियते तदा विषयः अन्ये एव भवति। तदा किम् एकः विषयः जातः भवति? यदि भिन्नः विषयः तदा तद् मननम् इति न कथ्यते, श्रुतार्थस्य मननम् इति न कथ्यते। श्रुतस्यैव अर्थस्य सम्यक् मननं कृत्वा निदिध्यासनं च अभ्यासं च विधाय तदनन्तरम् अनुभवोऽपि तत्समानविषयकः यदि भवति तदा श्रुतार्थः समीचीनतया श्रुतः इति वक्तुं शक्यते। अन्यथा श्रवणमेव न समग्रतया सम्पन्नं भवति। अतः श्रुतस्य अर्थस्य सम्यक् मननार्थं यदि अद्वैत सिद्धिग्रन्थस्य अभ्यासं वयं कुर्मः तर्हि अनेन मननं सम्यक् सम्पद्यते इति मम निश्चयः। अद्वैत सिद्धौ भवत् परिच्छेद चतुष्टये प्रथम परिच्छेद एव महान् वर्तते। ग्रन्थस्य अर्धभागात्मकः अयं प्रथम परिच्छेदो भवति। समग्रस्य अस्य परिच्छेदस्य एकः एव प्रधान प्रतिपाद्य विषयः अस्ति। किं तत् इत्युक्ते प्रपञ्च मिथ्यात्व अनुमानम्। इदं दृष्ट्वा झटिति अस्माभिः प्रपञ्च मिथ्यात्व अनुमाने
किमर्थम् एतावान् ग्रन्थः व्ययीक्रियते, महान् समयः खलु तत्पठने गच्छति मुमुक्षूणाम् इति। एवं ग्रन्थकाराणाम् आशयः वर्तते, अद्वैतं यत् श्रुत्या बोध्यते, यया श्रुत्या अद्वैतं बोध्यते तयैव श्रुत्या मिथ्यात्वमपि जगतः बोध्यते। अद्वैत सिद्धौ प्रारंभे यानि मिथ्यात्वानि पंचविधानि निरूपितानि, एतेषां पंचविधानामपि मिथ्यात्वानि श्रुत्याधारितानि सन्ति। एतेषां सर्वेषामपि मिथ्यात्वानां मूलं श्रुतिरस्ति। सदसद् विलक्षणत्वं जगतः निरूप्यते प्रथममिथ्यात्वे, तत्र श्रुतिरस्ति मूलप्रकृतेः सदसद् विलक्षणत्वबोधिका। अद्वैतसिद्धौ एव तदपि निरूप्यते। किमस्ति? ना सदासीत् नो सदासीत् तदानीम्। जगत्सृष्टेः प्राक्तनं वर्णनमिदं। तम आसीत् इति च अग्रे वाक्यमायाति। तर्हि यत् तमः आसीत् तत् तमः सद् भवेत् अथवा असद् भवेत् चेत् तर्हि पूर्ववाक्येन सह व्याघातः आयाति। ना सदासीत् नो सदासीत्, तर्हि यद् आसीत् इति उच्यते तत् सद् असद् विलक्षणम् इति अस्मात् श्रुतिवाक्यात् ऊहितुं शक्यते न वा? तर्हि इदमेव सदसद् विलक्षणत्वं मूलप्रकृतेर्यदुक्तं तत् प्रपञ्चस्यापि सिद्ध्यति। अस्तु, एतादृश सदसद् विलक्षणत्वरूपं यत् मिथ्यात्वमस्ति जगतः निरूप्यते महता आग्रहेण, तस्य प्रयोजनं किमस्ति मुमुक्षूणां कृते इत्युक्ते इदं प्रयोजनमस्ति। यदा ते जगतः मिथ्यात्वम् अवगच्छन्ति तदा जगत् प्रति तेषां मनसि या आस्था वर्तते, इच्छा आयाति, इच्छा उत्पद्यते, सा मिथ्यात्वरूपदोषदर्शनेन निराकृता भवति। केवलम् अनित्यत्वदर्शनमात्रेण अस्माकं मनः वैराग्यं प्राप्नोति इति न। अनित्यम् इति जानन्तोपि जगति वयम् इदानीमपि रमामहे, न किमपि नित्यं पश्यामः। सर्वमपि अनित्यम् इत्येव अस्माभिरनुभूयमानं सर्वम् अनित्यम् इति जानन्तोपि तत्रैव सुदृढां रतिं कुर्मः खलु। यदि तत्र मिथ्यात्वं दृढतया वयं जानीमः तर्हि तत्र सा रतिः न भवितुमर्हति। कश्चित् स्वप्ने स्वाप्निकं राज्यं मम भवतु अथवा धनलाभो मे भवतु इति इच्छति किम्? स्वप्ने मास्तु। कश्चित् यदि भगवान् यदि वदति तव स्वप्ने राज्यं दास्यामि इति, सा वदति मास्तु, दातव्यं चेत् इदानीं जागरिते दीयताम्। तत्र किं कोऽभिप्रायः? जागरिते यत् पश्यति तत् सत्यमिति सः मन्यते। स्वप्ने लब्धं मिथ्या इति सः जानाति। एवञ्च सत्यं राज्यादिकं वाञ्छति जनः, न अनृतम्। अनृतं नेष्यते, सत्यमेव अस्माभिरिष्यते। परन्तु सत्यमिति अन्यत्र मतिरस्ति, अतः तदिष्यते। एवं स्थिते जगति यदि मिथ्यात्वं वेदान्तैर्बोध्यते तच्च अस्माभिः सुदृढम् अवगम्यते, तदा अवश्यम् अस्माकं वैराग्यसिद्धेः अवसरः अस्ति। वैराग्यसिद्धिं विना तु कश्चित् मुमुक्षुः ज्ञानं प्राप्नोति इत्येतत्तु यदा चर्मवद् आकाशं वेष्टयिष्यन्ति मानवाः इति श्रुतेः एव उदाहरणं भवति, नैव सम्भवति। तर्हि प्रपञ्चमिथ्यात्वस्य श्रुत्या यत् प्रदर्शनं कृतं तत् प्रदर्शनं वस्तुगत्या वैराग्यसिद्ध्यर्थं भवति। कुमारलभट्टपादैरपि अयम् अंशः स्वीकृतः अस्ति। मिथ्यात्वकथनं वैराग्यसिद्धि आस्थानिवृत्त्यर्थम् अवादि बौद्धिः, तेषां पुरतस्तु बौद्धः आसन्।
बौद्धैः यत् प्रपञ्चस्य शून्यत्वम् अथवा मिथ्यात्वं वर्णितमस्ति तत्र एते कुमारलभट्टपादाः एकं समीचीनं दर्शनं पश्यन्ति। एतत्तु आस्थानिवृत्त्यर्थम् उक्तं, परन्तु एतैः ग्राहं गतास्तत्र कथञ्चिदन्ये। तर्हि तथैव अत्रापि अस्ति। प्रपञ्चस्य यत् मिथ्यात्वं तद् वैराग्यसिद्ध्यर्थं श्रुत्या वर्णितं, परन्तु मिथ्यात्वं कीदृशम् इत्येतत् अनालोच्य सत्यं जगद् भवेत् इति अस्माकं या मनसः स्थितिरस्ति, रागवशात् स्थितिः, यथा प्रपञ्चस्य सत्यत्व विरोधो न भवति तथैव कश्चन वेदान्तार्थः वर्णनीयः इति आग्रहयुक्तैः तस्य खण्डनं क्रियते। तर्हि अस्यां दशायां श्रुतेरेव अन्यथा व्याख्यानं तैः कर्तव्यम् आपतति। यतः ईदृशं मिथ्यात्वं श्रुत्या न बोध्यते इति, तदा बोधयितुं न शक्यते इति, श्रुत्या बोधयितुम् न शक्यते इति यदा उच्यते, तदा तादृशं मिथ्यात्वं श्रुत्या बोधयितुं शक्यते इति बोधनार्थम् एकम् उपपत्तिरूपं तात्पर्यलिङ्गम् अपेक्ष्यते। तद्विधया अद्वैतसिद्धिग्रन्थस्य उपयोगः। एवञ्च प्रपञ्चमिथ्यात्वनिरूपणस्य किञ्चित् मिथ्यात्वनिरूपणीयम् इति कृत्वा न तस्य मुमुक्षून् प्रति उपयोगः अस्ति। अत एव सिद्धिकारैः प्रथमपरिच्छेदस्य अन्ते एवं निरूप्यते उपाधिबाधप्रतिपक्षशून्यं विपक्षबाधागमसव्यपेक्षं दृश्यत्वम् अव्याहतम् अंबरादि मिथ्यात्वसिद्धौ सुदृढं हीमानम् एवमुक्त्वा द्वितीयपरिच्छेदारम्भे वदन्ति हेयं निरूप्य बन्धाख्यम्। हेयमेव अस्माकम् अधिकं वर्तते, अत एव तन्निरूपणे महान् ग्रन्थभागो गतः। इदानीम् आदेयम् अधुनोच्यते। हेयं निरूप्य बन्धाख्यं तन्निवृत्तेर्निबन्धनं यज्ञानं तदखण्डार्थम् आदेयम् अधुनोच्यते। एवञ्च पूर्वं हेयस्य निरूपणे महान् ग्रन्थभागः, आदेयस्य निरूपणे अग्रिमग्रन्थः, द्वितीयपरिच्छेदे तु अखण्डार्थस्य सम्यक् निरूपणं कृतमस्ति। तृतीये साधनस्य विचारः, चतुर्थे फलस्य विचारः। एवं रीत्या अयं ग्रन्थः महान् उपयुक्तः वर्तते मुमुक्षूणां जिज्ञासूनां च कृते। एकः इदानीं तथा समयः नास्ति, प्रायः समाप्तः वर्तते। किञ्चित् अद्वैतसिद्धिः इति सिद्धिपदं यदस्ति तत् सिद्धिपदं निश्चयपरतया व्याख्यातं ब्रह्मानन्दस्वामिपादैः। केवलम् अयम् एकः ग्रन्थः इति न, एतद् ग्रन्थस्य अभ्यासवशात् अस्माकं सुदृढः निश्चयो भवेत् अद्वैतमेव श्रुत्यर्थः, श्रुतितात्पर्यविषयः इत्येतत् निश्चेतुं शक्यते। मम कथनस्य अयम् अभिप्रायः वर्तते यत् अस्मिन् ग्रन्थे निरूपिताः याः युक्तयः, यद्यपि ग्रन्थस्य भाषा नव्य तर्कादृता सा भाषा जाता, अतः किञ्चित् काठिन्यम् अनुभूयेत, तथापि एतद् ग्रन्थ अध्ययनवेलायामेव नव्यतर्कस्याप्यभ्यासः भविष्यति, नव्यन्यायस्याप्यभ्यासः भविष्यति जिज्ञासूनां कृते इति अहं चिन्तयामि। तादृश अभ्यासेन इमं ग्रन्थम् अधीयानाः तत्र रतिं प्राप्नुयुः इति मम विशिष्टा निवेदना वर्तते। सम्यक् अवगतं चेत् अवश्यम् अस्माकं तत्र रतिर्भवति। परिष्काररीतिः कीदृशी इति अस्माभिरवगन्तव्या अस्ति। अस्तु, इदानीम् अहम् उपसंहारविषये आगच्छामि। अस्य अद्वैतसिद्धिग्रन्थस्य प्राथमिकः यः उपाधिवादान्तभागः, तस्य प्रतिवाक्यं पाठनं केवलं साररूपेण न, किन्तु प्रतिवाक्यं तात्पर्यनिरूपणपूर्वकं पाठनं विद्वांसः लब्धप्रतिष्ठाः अनेकशास्त्रविदः के.एस्. महेश्वरन् महोदयाः मासपर्यन्तं कुर्वन्ति इति श्रुतं। वस्तुतः तेषामपि पाठने अधिका रुचिः वर्तते। बहवः व्युत्पन्नाः छात्राः विद्वांसः कृताः एभिः विद्वद्भिः,
अतः अहं तेषां विषये अतीव सन्तोषम् अनुभवामि। तैः अस्य सत्रस्य सञ्चालनं पाठनम् अध्यापनं क्रियते इति महान् प्रमोदः मम वर्तते। एतादृश अभ्याससत्रस्य उद्घाटने मम किञ्चित् भाषितुम् अवकाशं दत्तवद्भ्यः स्वामिपादेभ्यः अहं मदीयां कृतज्ञतां निवेद्य, यावत् अस्मिन् काले मया वक्तुं शक्यमासीत् तावत् भवतां पुरतः निवेदितम् इति कृतज्ञतां निवेद्य अत्रैव उपसंहरामि इदं भाषणं। नमस्काराः। नमस्कारपूर्वकं धन्यवादाः महामहोपाध्यायाय डॉक्टर मणिद्रविड महाभागाय। विषयेषु ये सिद्धाः भवन्ति ते एव एवं शक्नुवन्ति प्रभाषितुम्। केन कारणेन अयं ग्रन्थः रचितः, अस्य परिशीलनेन च कः लाभः जिज्ञासूनां मुमुक्षूणां वा तात्पर्य निर्णयः अस्य ग्रन्थस्य अध्ययनेन कथं सिद्ध्यति इत्यादि अत्यन्तम् आवश्यकान् विचारान् प्रासंगिकान् अत्र उक्त्वा तात्विकं भाषणं विहितवान् अस्ति महाभागः। अत्यंत सरल शैल्या यद् वक्तव्यं तत् प्रतिपादितम्। द्रविड महाभागः अस्माकं विश्वविद्यालयं प्रति असकृत् साक्षात् अत्र आगतः आसीत्। यदा एव अत्र आगतं तद् व्याख्यानेन श्रोतारः इत्युक्ते शास्त्रार्थं जिज्ञासवः छात्राः अध्यापकाः अन्ये विद्वांसश्च अत्यन्तं लाभान्विताः आसन्। अनेके यतयः अपि मठस्य तद्भाषणेन आनन्दं प्राप्तवन्तः। एवं भूतः विद्वान् अत्र आगत्य अस्मिन् आरम्भसत्रे भाषणं विधाय सर्वान् बोधितवान् अस्ति इति पुनः सनमोवाकं महोदयाय धन्यवादान् समर्पयामः। अस्मिन् स्वाध्याय सत्रे मुख्यः ऋत्विक् मुख्य व्याख्याता डॉक्टर महेश्वरन् महोदयः विद्यते। महेश्वरस्यापि हार्दं स्वागतं व्याहरामः। मीमांसायाम् अद्वैत वेदान्ते च प्राप्त कौशलः अयं विद्वान् सम्प्रति मद्रपुरी संस्कृत महाविद्यालये अद्वैत वेदान्ते सहायकाध्यापकत्वेन सेवानिरतः। महेश्वरेण तिरुपतिस्थात् राष्ट्रीय संस्कृत विद्यापीठात् सम्प्रति राष्ट्रीय संस्कृत विश्वविद्यालयत्वेन संवृत्तात् ब्रह्मसूत्र भाष्य भामत्यां मीमांसा न्याय संचारः इति विषये शोध कार्यं संपाद्य विद्यावारिध्युपाधिः प्राप्तः। शृंगगिरौ महागणपति वाक्यार्थ सभायां कांचीपुरस्य शंकर मठे विद्वत् सदसि अन्य सभासु च शास्त्रार्थं कृतवान् अयं बहुभिः बहुमानैः उपाधिभिश्च भूषितः। यथा शृंगेरी मठात् सुवर्णांगुलीयकेन, भारतस्य राष्ट्रपतेः महर्षि बादरायण व्यास सम्मानेन, कांची वेद वेदांत शास्त्र सभायाः पूर्व मीमांसा रत्नम् इत्यनेन, तेनाली सुधर्म रक्षण परिषदा अद्वैत सिद्धि रत्नाकरोपाधिना च सम्मानितः अस्ति। एवं भूतः विद्वद्वरः महेश्वरन् अत्र आगत्य व्याख्यास्यति इति मोदं वहामः। आरम्भसत्रमिदम् अत्रैव समाप्तिं गच्छति। ततः प्राक् प्रासंगिकं किञ्चिदुच्यते। अयि भागग्राहिणः भवन्तः सर्वेपि नियततया प्रत्यहम् उपस्थिताः भवन्तु।
प्रतिसायं यथा समये प्रविशन्तु अत्र। यथा समये प्रवेशः इत्यस्य इदम् आपूतं निर्दिष्ट समयात् 5 निमेषान् पूर्वं विद्युदन्तर्जाल माध्यमेन अत्र प्रवेशः। अनेन तांत्रिक क्लेशः निवार्यते, अपि च शास्त्रार्थग्रहणे मतिः सिद्धा प्रसन्ना स्यात्। अतः यथा समयम् उपस्थितिः काङ्क्ष्यते। अन्यच्च अभ्याससत्रमिदं तदैव सार्थकं स्यात् यदा भागग्रहीतृभिः अभ्यासः क्रियेत। अतः अस्माभिः किञ्चित् अभ्यासकार्यं गूगल फॉर्म रूपेण प्रेष्यते। आचार्याद् अधीतस्य पुनरवलोकनार्थं विषयदार्ढ्य प्राप्त्यर्थं च तत् पत्रं गूगल फॉर्म इत्येतत् अवश्यं पूरयन्तु। भवतः वैद्युतपत्रसङ्केते इदं प्रेष्यते। ईमेल एड्रेस वैद्युतपत्रसङ्केते इदं प्रेष्यते। ये इदं कार्यं पूरयन्ति अपि च प्रतिसायं यथा समयम् उपतिष्ठन्ते ते एव अभ्याससत्रस्य अन्ते प्रमाणपत्रभाजः भवेयुः। पुनरेकवारम् इदमुच्यते। इतः यत् अभ्यासकार्यं दीयते तद् अवश्यं पूरणीयं। प्रतिसायं यथा समयम् उपस्थातव्यं च। इदं ये कुर्वन्ति, इदं कार्यद्वयं ये सम्पादयन्ति ते एव प्रमाणपत्रम् अर्हन्ति। व्याख्यानावसरे यदि कश्चन विषयः जटिलः भायात् तर्हि प्रश्नः कर्तुं शक्यः, किन्तु सल्लापमञ्जूषायां लिखित्वा स्थापयत। सल्लापमञ्जूषा चैट बॉक्स मध्ये लिखित्वा स्थापयत। महेश्वरन् महोदयः इदमपि उक्तवान् अस्ति यत् व्हाट्सएप द्वारा तं प्रति प्रश्नाः प्रेषयितुं शक्याः। यथा योग्यं विधास्यति सः। तस्य व्हाट्सएप संख्या अस्माभिः भवतां वैद्युतपत्रसङ्केते प्रेष्यते। सम्प्रति अपि तत् सल्लापमञ्जूषायां स्थापयितुं शक्यते। शुभव्रत इदं तत्र स्थापय। संख्यां महेश्वरन् महोदयस्य संख्यां तत्र स्थापय। अनेन समाप्तिम् एष्यति इदं सत्रं। पुनः भवतां सर्वेषां यथा योग्यं प्रीतिशुभाशयादिकं विधाय मदीयं वाग्व्यापारं विरमयामि। भगवत्कृपया अयम् अध्ययनरूपः यज्ञः निर्विघ्नतया परिसमाप्तिं गच्छतु। अयम् आरम्भः सर्वेषां शुभाय भूयात्। सर्वेषां ज्ञानलाभाय श्रेयसे च कल्पिशिष्ट इति भगवती संप्रार्थ्य विरम्यते। ओम शांति शांति शांतिः। हरिः ओम तत्सत्। श्रीरामकृष्णार्पणमस्तु। जय राम कृष्ण। स्थापकाय च धर्मस्य सर्वधर्मस्वरूपिणे अवतारवरिष्ठाय रामकृष्णाय ते नमः।
रामकृष्णाय ते नमः।